वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वला। ఓం నమో భగవతే వెంకటేశాయ సప్తగిరిసుందరాయ నమో నమః. శుభోదయం. ఆనందాన్ని కలిగించేటువంటి శోభకృనామ సంవత్సరం ఉత్తరాయణం, శిశిర ఋతు పాల్గొన మాసంలో చక్కని అందమైనటువంటి బృహస్పతి వారం, గురువారం అనేటువంటి చక్కని శుభతిథి, శుభనక్షత్ర, శుభయోగ, శుభకరణ పూర్వకమైనటువంటి వారంలో అదిగో తిరుచ్చకనూరు మహాసామ్రాజ్ఞి పద్మావతీదేవి తమ యొక్క నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని గర్భాలయ సమీపంలోని తిరు కళ్యాణ మండపంలో నిర్వహించుకుంటూ ఉండేటువంటి శుభక్షణాలు, సాక్షాత్తు విశ్వనాయకుడైనటువంటి దేవదేవుడు అదిగో సాక్షిభూతంగా తాను అందాన్ని వెలయిస్తున్నటువంటి అమ్మవారి యొక్క హస్తపద్మాన్ని అందుకోవడానికి సన్నద్ధమై భక్తులను ఆశీర్వదిస్తూ భక్త సంకల్పపూర్వకంగా సాగుతున్నటువంటి కళ్యాణాన్ని సాక్షిభూతంగా దర్శిస్తున్నటువంటి మంగళకరమైన క్షణాలు. అమ్మా, నమస్తే గరుడారూఢే కోలాసురభయంకరీ సర్వపాపహరే దేవీ మహాలక్ష్మి నమోస్తుతే. పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి చక్కగా అదిగో కైంకర్యపరులు నిత్యతిరు కళ్యాణాన్ని విశ్వక్సేన ఆరాధనాపూర్వకంగా ఆరంభిస్తూ కోలాసురుడనేటువంటి రాక్షసుణ్ణి అలవోకగా సంహరించినటువంటి గరుడారూఢ అయినటువంటి అమ్మవారి యొక్క దివ్య స్వరూపాన్ని చక్కగా సంభావిస్తూ సమస్త పాపాలను హరింపజేసేటువంటి మహాలక్ష్మి అమ్మా మీకు నమస్సుమాంజలులు అంటూ పద్మావతీదేవిని కీర్తిస్తూ ఉన్నారు. నమస్తేస్తు మహామాయే అంటూ ఆ తల్లి కీర్తించబడుతూ అదిగో వేదమంత్రాలతో స్వీకరిస్తున్నారు కళ్యాణం. పద్మావతీ రమణ గోవింద గోవింద. పవిత్రేణ పునాహిమా శుక్రేణ దేవదీద్యత్ అగ్నే కృత్వా క్రతో గుమ్రణో యత్తే పవిత్రమర్చిషే అగ్నే వితతమంతరా బ్రహ్మతేన పుణేమహే ఉభాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పుణేమహే వైశ్వదేవీ పునతే దేవ్యాగాత్ యస్యై భక్వేస్తనువో వీతపృష్ఠాః తయా మదంతః సధమాద్యేషు వయజ్ఞస్యామపతయోరయీణాం వైశ్వానరో అశ్మభర్మా పునాతో వాతః ప్రాణేనే శిరోమయో భూః ద్యావా పృథివీ పయసా పయోభిః ఋతావరే యజ్ఞియేమా పునీతాం బృహద్భిः సవితస్త్రిభిः పరిశిష్టైర్దేవమన్మభిः అగ్నే దక్షైః పునాహిమా येन देवा अपुनता येनापो दिव्यांगसः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरध्येते ऋषिभिः सम्भृतगं रसम् सर्वगं सपूतमश्नाति स्वरितं मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतगं रसम् तस्मै सरस्वते दुहे
क्षीरकं सर्पिर्मधोदकम् पावमाने स्वस्तयनेः सुदुर्गाहि पयस्वतेः ऋषभिः संभृतो रसः ब्राह्मणेष्वमृतकम् हितम् पावमानेर्दिशन्तु नः इमल्लोकमथो अमम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुर्गाहि घृतश्च्युतः ऋषभिः संभृतो रसः ब्राह्मणेष्वमृतकम् हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्रजापत्यं पवित्रम् शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुणेमहे इन्द्रस्वनुनीति सहमा पुनातो सोमस्वस्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु भेषजम् षण्णो अस्तुद्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 स्वाहाग्निनेत्रेभ्यो देवेभ्यः पुरसद्भ्यः स्वाहा यमनेत्रेभ्यो देवेभ्यो दक्षिणसद्भ्यः स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यः पश्चात्सद्भ्यः स्वाहा मित्रावरोणनेत्रेभ्यो वा मरुन्नेत्रेभ्यो वा देवेभ्यः उत्तरसद्भ्यः स्वाहा सोमनेत्रेभ्यो देवेभ्यः उपरिसद्भ्यो द्वस्मद्भ्यः स्वाहा ये देवा अग्निनेत्राः पुरसदस्तेभ्यः स्वाहा ये देवा यमनेत्रा दक्षिणसदस्तेभ्यः स्वाहा ये देवा विश्वदेवनेत्राः पश्चात्सदस्तेभ्यः स्वाहा ये देवा मित्रावरुणनेत्रा वा वरुणनेत्रा वोत्तरसदस्तेभ्यः स्वाहा ये देवा सोमनेत्रा उपरिसदोद्वस्वन्दस्तेभ्यः स्वाहा अग्ने सहस्वप्रताना अभिमादेरपास्य दुष्टरस्तरन्नरादेर्वर्चोदा यज्ञवाहसे देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् ओष्णाहस्ताभ्याम् उपाग्नशोर्वीर्येण जुहोमि ततज्ञरक्षस्वाहा रक्षासां तावधाय वधिष्म रक्षामुष्यत्वावधाय ममावधिष्मा युषाणाद्वाद्यस्य वेतु स्वाहा अपो देवा मधो मतेरगृभ्रन्नोर्जस्वतेराजस्वश्चितानाः याभिर्मित्रावरुणा अभ्यषिञ्चन्याभिरिन्द्रमणाय अत्यरादेः विष्णु ऊर्मिराशिराष्ट्रदाराष्ट्रं मे देहि स्वाहा विष्णु ऊर्मिराशिराष्ट्रदाराष्ट्रममुष्मे देहि वृषसेनाशिराष्ट्रदाराष्ट्रं मे देहि स्वाहा वृषसेनाशिराष्ट्रदाराष्ट्रममुष्मे देहि
अर्थेतस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहार्थेतस्थराष्ट्रदाराष्ट्रममुष्मे दत्त ओजस्वतेस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहोजस्वतेस्थराष्ट्रदाराष्ट्रममुष्मे दत्त आपपरिभागने स्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहापपरिभागने स्थराष्ट्रदाराष्ट्रममुष्मे दत्त अपाम्बतेरसिराष्ट्रदाराष्ट्रं मे देहि स्वाहापाम्बतेरसिराष्ट्रदाराष्ट्रममुष्मे देहि अपाङ्गर्भोऽसिराष्ट्रदाराष्ट्रं मे देहि स्वाहापाङ्गर्भोऽसिराष्ट्रदाराष्ट्रममुष्मे देहि सूर्यावर्चसस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा सूर्यावर्चसस्थराष्ट्रदाराष्ट्रममुष्मे दत्त सूर्यत्वचस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा सूर्यत्वचस्थराष्ट्रदाराष्ट्रममुष्मे दत्त व्रजक्षतस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा व्रजक्षतस्थराष्ट्रदाराष्ट्रममुष्मे दत्त वाशास्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा वाशास्थराष्ट्रदाराष्ट्रममुष्मे दत्त मान्दास्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा मान्दास्थराष्ट्रदाराष्ट्रममुष्मे दत्त शक्वारेस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा शक्वारेस्थराष्ट्रदाराष्ट्रममुष्मे दत्त जानभृथस्तराष्ट्रदाराष्ट्रं मे दत्त स्वाहा जानभृथस्तराष्ट्रदाराष्ट्रममुष्मे दत्त विश्वभृथस्तराष्ट्रदाराष्ट्रं मे दत्त स्वाहा विश्वभृथस्तराष्ट्रदाराष्ट्रममुष्मे दत्त श्रेष्ठास्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहा श्रेष्ठास्थराष्ट्रदाराष्ट्रममुष्मे दत्त आपस्वाराज्ञस्थराष्ट्रदाराष्ट्रममुष्मे दत्त सम्मधोमतेर्मधोमते विपृच्छन्तां महे क्षत्रियायवन्वानाः अनाधृष्टास्य ददसहौजसा महे क्षत्रियाय दधते सविता त्वा प्रसवानाज्ञसुमतामग्निर्गृहपातेनाज्ञ सोमो वनस्पतेनां बृहस्पतिर्वाच इन्द्रो ज्येष्ठ्याय रुद्रः पाशूनां मित्रः सत्याय वरुणो धर्मापतेनाम् इमं देवा असपत्नज्ञासो बध्वं महते क्षत्राय महते ज्येष्ठ्याय ये मामोष्या पुत्रममुष्या पुत्रमस्ये विषे एष वः कुरवो राजेश वः पञ्चाला राजा सोमोऽस्माकं ब्राह्मणानाज्ञराजा सोमस्य त्विषेरस्य अग्नये स्वाहा सोमाय स्वाहा सवित्रे स्वाहा सरस्वत्यै स्वाहा ओष्णे स्वाहा बृहस्पतये स्वाहा इन्द्राय स्वाहा गणेशाय स्वाहा श्लोकाय स्वाहा घोषाय स्वाहा
भगाय स्वाहा आर्यम्ने स्वाहा सवितुर्वः प्रसव उत्पन्नां यच्छद्रेण पवित्रेण सूर्यस्य रश्मिभिः अनेभृष्टमसि वाचो बन्धुस्तपोजा सोमस्य धात्रमसि स्वाहा राजस्वाहा सधमादोद्युम्निरायता अनाधृष्टा अपस्योऽवसानाः पत्स्यासु चक्रे वरुणः सधस्थामपाग् शिशुर्मातृतामास्वन्तः क्षत्रस्योल्बमसि क्षत्रस्य जरायवसि क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि इन्द्रस्य वार्त्राघ्नमसि त्वयायं वृत्रं वद्यान्मित्रस्यासि वरुणस्यासि रुजासि ध्रुवासि क्षुपासि पातेनं प्राञ्चं पातेनं प्रत्यञ्चं पातेनं तिर्यञ्चं दिग्भ्यः पाद आविर्मार्या आवित्त अग्निर्गृहपातिरावित्त इन्द्रो वृद्धश्रावा आवित्तः पूषा विश्ववेदा आवित्तो मित्रावरुणो धृतव्रतौ आवित्तेद्यावा पृथिवी विश्वशम्भो आवित्तादिरुषर्मा अवेष्टादन्तशोक प्राचेमारोह गायत्रे त्वावतो कथं तरज्ञसामत्रवस्तोमो वसन्तर्तो ब्रह्मद्रवेणम् दक्षिणामारोह तृष्टत्वावतो बृहत्सामा पञ्चदशस्तोमोऽग्रेष्मरतो क्षत्रं द्रवेणम् प्रतेजे मारोह जगते त्वावतो वैरोपज्ञसामा सप्तदशस्तोमो वर्षार्तुर्विद्रवेणम् उदेजे मारोहानुष्टुप्त्वावतो वैराजज्ञसामेः गविज्ञसस्तोमः शरदृत फलं द्रवेणम् ऊर्ध्वमारोह पङ्क्तिस्त्वावतो शाक्वरैवते सामाने तृणवत्रयस्त्रिज्ञसौ स्तोमो हेमन्तशिशिराऋतो वर्चो द्रवेणम् प्रत्यस्तन्नमो च शिरः सोमस्य त्विषेरसि तवेव मे त्विषर्भूयात् मृत्योः पाह्योजोऽसि सहो अस्य मृतामसे हिरण्यरोप उषसो विरोभ उभा इन्द्र उदितः सूर्यश्च आरोहतं वरुणमित्रगर्तं ततश्चक्षाधामदेदिन्दुदिञ्च मित्रासि वरुणासि सोमस्य त्वाद्युम्नेनाभिषिञ्चाम्यग्निर्व्राजसा सूर्यस्य वर्चसा इन्द्रस्येन्द्रियेण मरुतामोजसा क्षत्राणां क्षत्रपतिर्ध्यते दिद्योन्पाहे इमं देवा असपत्नग्सो बद्धं महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्याय एमामो ममोष्य पुत्रममोष्याः पुत्रमस्य विषे एष वः कुरवो राजेश वः पञ्चाला राजा सोमोऽस्माकं ब्राह्मणानाग्नराजा प्रपर्वातस्य वृषभस्य पृष्ठान्नावश्चरन्ते स्वस्य च ययानाः ता आववृत्रान्नधरा गुदत्ता अहिं बोध्न्यमनुरेयमाणाः
विष्णोर्विक्रमाणमसि विष्णोर्विक्रान्तमसि विष्णोऽक्रान्तमसि प्रजापतेन त्वदेतान्यन्यो विश्वा रूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तवयज्ञस्याम पतयोरयेणाम् रुद्रयत्ते क्रविपरन्नाम तस्मै हुतमस्य मेष्टमसि स्वाहा इन्द्रस्य वज्रोऽसि मित्रावरुणयोस्त्वा प्रशास्त्वा प्रशिषायुनज्मे अव्याधाये त्वा स्वधाये त्वारिष्टफल्गुणः मरुताम्रसवेन जयापा मनसा समिन्द्रियेण माता इन्द्रते वयन्दोराषालयुक्तासो अब्रह्मता विदसामः तिष्ठारथमधियद्वज्रहस्तारश्मिन् वयुवसेष्वश्वान् अग्नये गृहपातये स्वाहा सोमाय वनस्पतय स्वाहा इन्द्रस्येन्द्रियाय स्वाहा मरुतामोजसे स्वाहा पृथिवीमातर्मामाहिज्ञशर्मा अहं त्वाम् अग्नशस्योजषद्वसोरं दर्क्षसद्धोता वेदिषदते धर्तुरो न सत् वृषद्वारसदृतसद्यो ओमसदब्जा गोजारतज अद्रजारतं बृहत् यदस्यायोरस्यायोर्मे देहि यङ्गासि वर्चोऽसि वर्चोः मे देहि ॐ यस्योर्जम्मये देहेन्द्रस्य वाम् बाहो वीर्यकृता उपावाहरामे स्योनासे सुषदासे क्षत्रस्य योनेरसे स्योनामासेद सुषदामासेद क्षत्रस्य योनिमासेद निशासादधृतौ रातो वरुणस्वा साम्राज्याय सुक्रतोः अभिभोरस्य नामेतास्ते पञ्चदिश कल्पन्ताम् ब्रह्मज्ञस्त्वं ब्रह्मासे सवितासे सत्यप्रसवो वरुणासि सत्यौजाः इन्द्रोऽसि विशौजा रुद्रोऽसि शुशेवः प्रियङ्करश्रेयस्करभूयस्करः इन्द्रस्य वज्रोऽसि तेन मेरध्या अग्नः पृथुर्धर्मानस्पतिर्युषाणो अग्नः पृथुर्धर्मानस्पतेः आद्यस्य हविषो वेतु स्वाहा स्वाहा कृता सूर्यस्य रश्मिभरयतध्वग् सजातानां मध्यमेष्ठ्याया सवित्रा प्रासवित्रा सरस्वत्या वाचा त्वष्ट्रारूपे पूष्णा पशुभिरिन्द्रेणास्मै बृहस्पतिना ब्रह्मणा वरुणेनौजसाग्निना तेजसा सोमेन राज्ञाः विष्णुना देवतया दशम्यमै यज्ञं विष्णुमाप्नवाने अश्वेभ्यां पच्चस्व सरस्वत्यै पच्चस्वेन्द्राय सूत्राम्ने पच्चस्व वायोः पूतः पवित्रेण प्रत्यं सोमो अतिश्रुतः इन्द्रस्य युज्यः सखाः
कुविदङ्गयवमन्तो यवञ्चिद्यथादान्त्यानुपूर्वं वियोया इहे हेषां कृणुहि भोजनानि ये बर्हिष नम उक्तिर्न जग्मुः उपयामगृहेतस्यश्वेभ्यां वैषते योनिर्माध्येभ्यां यामगृहेतस्यश्वेभ्यां त्वा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ने युवज्ञसुरामामश्विना नमोचा आसुरे स च विपिपानासो भस्पते इन्द्रं कर्म स्वावतम् पुत्रमेव पितरा अश्विनोभेन्द्रावधः काव्यैर्दग्धसनाभिः यत्स्वरामं व्यपेवश्चेभिः सरस्वते त्वामघवन्नभिष्णक् वै एषः शिशीर्षति यः संग्राममिति संग्रामं जिगीषति अग्निः खलु वै देवानां वाजसृदिति वाजासृत् अग्निम् एव वाजसृतमिति वाजासृतं स्वेन भागधेयेनेति भागधेयेन उपेति धावति धावति वाजं हन्ति वृत्रं जयति तं संग्राममिति संग्रामम् अथो इति अग्निः इवा न प्रतिधृष इति प्रतिधृषे भवति अग्नये अग्निवत इत्यग्निवत पुरोडाशम् अष्टाकपालमित्यष्टाकपालं दृति वपेत् यस्य अग्नौ अग्निम् अभ्युद्धरेयुरित्यभि उद्धरेयुः निर्दिष्टभाग इति निर्दिष्टभागः वै एतयोः अन्यः अनिर्दिष्टभाग इत्यनिर्दिष्टभागः अन्यः तौ सम्भवन्तविति सम्भवन्तौ यजमानम् अभीसमिति भवतः सः ईश्वरः आर्तिम् आर्तोरित्या अर्थोः यत् अग्नये अग्निवत इत्यग्निवत निर्वपतीति निवपति भागधेयेनेति भागधेयेन एव एनौ शमयति न आर्तिम् एति ऋच्छति यजमानः अग्नये ज्योतिष्मते पुरोडाशम् अष्टाकपालमित्यष्टाकपालं निरिति वपेत् यस्य अग्निः उद्धृत इत्युत हृतः अहुते अग्निहोत्र इत्यग्निहोत्रे उद्वायेदित्युत वायेत् अपरः आदीप्येत्य आदीप्य अनुद्धृत्य इत्यनु उद्धृत्यः इति आहुः तत् तथा अनाकार्यं यत् भागधेयमिति भागधेयम् अभीति पूर्वः उद्ध्रियत इत्युत ह्रियते किम् अपरः अभि उदिति ह्रियेत इति तानि एव अवक्षानानीत्यवक्षानानि सन्निधायेति सन्निधाय मन्थेत् इतः प्रथमं यज्ञे अग्निः स्वात् योनेः अधीति जातवेदा इति जातवेदाः सह गायत्र्या तृष्टुभा जगत्या देवेभ्यः हव्यं वहतु प्रजानन्निति प्राजानन् इति छन्दोभिरिति छन्दःभिः एव एनं स्वात् योनेः प्रेति जनयति एषः वासः अग्निः इति आहुः ज्योतिः तु वै अस्य परापतितमिति परापतितम् इति यत् अग्नये ज्योतिष्मते निर्वपतीति निवपति यत् एव अस्य ज्योतिः परापतितमिति परापतितं तत् एव अवेति रुन्धे वैश्वानरं द्वादशकपालमिति द्वादशकपालं दरिति वपेत् वारुणं चरुं दधिक्रावण्ण इति दधिक्रावण्णे चरुम् अभिशस्यमान इत्यभिशस्यमानः यत् वैश्वानरः द्वादशकपाल इति द्वादशकपालः भवति संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरेणेति संवत्सरेण एव एनं स्वदयति
अपेति पापं वर्णं हते वारुणेन एव एनं वरुणपाशादिति वरुणपाशात् मुञ्चति दधिक्रावण्येति दधिक्रावण्णा पुनाति हिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनाति एव एनम् आद्यम् अस्य अन्नं भवति एता एव निरतिमपेत् प्रजाकाम इति प्रजाकामः संवत्सर इति संवत्सरः वै एतस्य अशान्तः योनिं प्रजाया इति प्राजायै पशूनां निरति दहति यः अलम् प्रजाया इति प्राजायै सन् प्रजामिति प्राजाम्ना विन्दते यत् वैश्वानरः द्वादशकपाल इति द्वादशकपालः भवति संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरमिति संवत्सरम् एव भागधेयेनेति भागधेयेन शमयति सः अस्मै शान्तः स्वात् योनेः प्रजामिति प्राजाप्रेति जनयति वारुणेन एव एनं वरुणपाशादिति वरुणपाशात् मुञ्चति दधिक्रावण्येति दधिक्रावण्णा पुनाति हिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनाति एव एनं विन्दते प्रजामिति प्राजा वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरतिमपेत् पुत्रे जाते यत् अष्टकपाल इत्यष्टकपालः भवति गायत्र्या एव एनं ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन पुनाति यत् नवकपाल इति नवकपालः त्रिवृतेति त्रिवृता एव अस्मिन् तेजः दधाति यत् दशकपाल इति दशकपालः विराजेति विराजा एव अस्मिन् अन्नाद्यमित्यन्न अद्यं दधाति यत् एकादशकपाल इत्येकादशकपालः त्रिष्टुभा एव अस्मिन् इन्द्रियं दधाति यत् द्वादशकपाल इति द्वादशकपालः जगत्या एव अस्मिन् पशून् दधाति यस्मिन् जाते एताम् इष्टिं निर्पपतीति निःपपति पूतः एव तेजस्वी अन्नाद इत्यन्न अदः इन्द्रियावी पशुमानिति पशुमान् भवति अवेति वै एषः सुवर्गादिति सुवहागात् लोकात् छिद्यते यः दर्शपूर्णमास याजीति दर्शपूर्णमास याजी सन् अमावास्यामित्यमावास्यां वा पौर्णमासीमिति पौर्णमासी वा अतिपादयतीत्यतिपादयति स्वर्गायेति सुवहागाय हि लोकाय दर्शपूर्णमासाविति दर्शपूर्णमासौ इज्येते इति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरतिमपेत् अमावास्यामित्यमावास्यां वा पौर्णमासीमिति पौर्णमासीं वा अतिपाद्येत्यतिपाद्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरमिति संवत्सरम् एव प्रीणाति अथो इति संवत्सरमिति संवत्सरम् एव अस्मै उपेति दधाति सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्य इति समष्ट्यै अथो इति देवता आह एव अन्वारभ्येत्यनु आरभ्य सुवर्गमिति सुवहागं लोकम् एति वीरहेति वीरः वै एषः देवानां यः अग्निम् उद्वासयत इत्युत वासयते न वै एतस्य ब्राह्मणाः ऋतायव इत्यर्थायवः पुरा अन्नम् अक्षन् आग्नेयम् अष्टकपालमित्यष्टकपालं निरतिमपेत् वैश्वानरं द्वादशकपालमिति द्वादशकपालम् अग्निम् उद्वासयिष्यन्नित्युत वासयिष्यन् यत् अष्टकपाल इत्यष्टकपालः भवति अष्टाक्षरेत्यष्टाक्षरा गायत्री गायत्रः अग्निः यावान् एव अग्निः तस्मै आतिथ्यं करोति
अथो इति यथा आजनं यते अवसं करोति तादृक् एव तत् द्वादशकपाल इति द्वादश कपालः वैश्वानरः भवति 12 मासाः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः खलु वै अग्नेः योनिः स्वाम् एव एनं योनिं गमयति आद्यम् अस्य अन्नं भवति वैश्वानरं 12 कपालमिति 12 कपालं निरिति वपेत् मारुतं 7 कपालमिति 7 कपालं ग्रामकाम इति ग्रामकामः आहवनीय इत्याहवनीये वैश्वानरम् अधीति श्रयति गार्हपत्य इति गार्हपत्ये मारुतं पापवस्य सस्येति पापवस्य सस्य विधृत्य इति विधृत्यै 12 कपाल इति 12 कपालः वैश्वानरः भवति 12 मासाः संवत्सर इति संवत्सरः संवत्सरेणेति संवत्सरेण एव अस्मै स जातानिति सा जातान् च्यावयति मारुतः भवति मरुतः वै देवानां विषः देवविषेनेति देवविषेण एव अस्मै मनुष्यविषमिति मनुष्यविषम् अवेति रुन्धे 7 कपाल इति 7 कपालः भवति 7 गणा इति 7 गणाः वै मरुतः गणश इति गणाशः एव अस्मै स जातानिति सा जातान् अवेति रुन्धे अनूच्यमान इत्यनु उच्यमाने एति साधयति विषम् एव अस्मै अनुवर्त्मानमित्यनुवर्त्मानं करोति आदित्यं चरुं निरिति वपेत् संग्राममिति संग्रामम् उपप्रयास्यन्नित्युपप्रयास्यन् इयं वै अदितिः अस्याम् एव पूर्वे प्रतीति तिष्ठन्ति वैश्वानरं 12 कपालमिति 12 कपालं निरिति वपेत् आयतनमित्या आयतनं गत्वा संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सर इति संवत्सरः खलु वै देवानाम् आयतनमित्या आयतनम् एतस्मात् वै आयतनादित्या आयतनात् देवाः असुरान् अजयन् यत् वैश्वानरं 12 कपालमिति 12 कपालं निर्पपतीति निःपपति देवानाम् एव आयतन इत्या आयतने यतते जयति तं संग्राममिति संग्रामम् एतस्मिन् वै एतौ मृजाते इति यः विद्विषाणयोरिति विद्विषाणयोः अन्नम् अत्ति वैश्वानरं 12 कपालमिति 12 कपालं निरिति वपेत् विद्विषाणयोरिति विद्विषाणयोः अन्नम् जग्ध्वा संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरस्वदितमिति संवत्सरस्वदितम् एव अत्तेन अस्मिन् मृजाते इति संवत्सरायेति संवत्सराय वै एतौ समिति अमाते इति यौ सममाते इति अमाते एतयोः यः पूर्वः अभिदृश्यतीत्यभिदृश्यति तं वरुणः गृह्णाति वैश्वानरं 12 कपालमिति 12 कपालं निरिति वपेत् सममानयोरिति सममानयोः पूर्वः अभिदृश्येत्यभिदृश्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरमिति संवत्सरम् एव आप्त्वा निर्वरुणमिति निःवरुणम् परस्तात् अभीति दृश्यति न एनं वरुणः गृह्णाति आव्यं वै एषः प्रतीति गृह्णाति यः अविं प्रतिगृह्णातीति प्रतिगृह्णाति वैश्वानरं 12 कपालमिति 12 कपालं निरिति वपेत् अविं प्रतिगृह्येति प्रतिगृह्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरस्वदितामिति संवत्सरस्वदिताम् एव प्रतीति गृह्णाति न आव्यं प्रतीति गृह्णाति
आत्मनः वै एषः मात्राम् आप्नोति यः उभयादत् प्रतिगृह्णातीति प्रतिगृह्णाति अश्वं वा पुरुषं वा वैश्वानरं द्वादश कपालमिति द्वादश कपालं निरिति वपेत् उभयादत् प्रतिगृह्येति प्रतिगृह्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरस्वदितमिति संवत्सरस्वदितम् एव प्रतीति गृह्णाति न आत्मनः मात्राम् आप्नोति वैश्वानरं द्वादश कपालमिति द्वादश कपालं निरिति वपेत् सनिम् एष्यन् संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः यदा खलु वै संवत्सरमिति संवत्सरं जनतायां चरति अथ सः धनार्घ इति धनार्घः भवति यत् वैश्वानरं द्वादश कपालमिति द्वादश कपालं निर्वपतीति निवपति संवत्सरसातामिति संवत्सरसाताम् एव सनिम् अभिप्रेति च्यवते दानकामा इति दानकामाः अस्मै प्रजा इति प्राजाः भवन्ति यः वै संवत्सरमिति संवत्सरं प्रयुज्य न विमुञ्चतीति विमुञ्चति अप्रतिष्ठान इत्यप्रतिष्ठानः वै सः भवति एतम् एव वैश्वानरं पुनः आगत्य निरिति वपेत् यम् एव प्रयुङ्क्त इति प्रायुङ्क्ते तं भागधेयेनेति भागधेयेन वीति मुञ्चति प्रतिष्ठित्या इति प्रतिष्ठित्यै यया रज्ज्वा उत्तमामित्युत्तमां गाम् आजेदित्या अजेत् तां भ्रातृव्याय प्रेतिहिणुयात् निरृतिमिति निहिरितिम् एव अस्मै प्रेतिहिणोति ऐन्द्रं चरुं निरिति वपेत् पशुकाम इति पशुकामः ऐन्द्राः वै पशवः इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै पशून् प्रेति यच्छति पशुमानिति पशुमान् एव भवति चरुः भवति स्वात् एव अस्मै योनेः पशून् प्रेति जनयति इन्द्राय इन्द्रियावत इति इन्द्रियावते पुरोडाशम् एकादश कपालमित्येकादश कपालं निरिति वपेत् पशुकाम इति पशुकामः इन्द्रियं वै पशवः इन्द्रम् एव इन्द्रियावन्तमिति इन्द्रियावन्तं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै इन्द्रियं पशून् प्रेति यच्छति पशुमानिति पशुमान् एव भवति इन्द्राय घर्मवत इति घर्मवते पुरोडाशम् एकादश कपालमित्येकादश कपालं निरिति वपेत् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः ब्रह्मवर्चसमिति ब्रह्मवर्चसं वै घर्मः इन्द्रम् एव घर्मवन्तमिति घर्मवन्तं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति इन्द्राय अर्कवत इत्यर्कवते पुरोडाशम् एकादश कपालमित्येकादश कपालं निरिति वपेत् अन्नकाम इत्यन्नकामः अर्कः वै देवानाम् अन्नम् इन्द्रम् एव अर्कवन्तमित्यर्कवन्तं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्नादः एव भवति इन्द्राय घर्मवत इति घर्मवते पुरोडाशम् एकादश कपालमित्येकादश कपालं निरिति वपेत् इन्द्राय इन्द्रियावत इति इन्द्रियावते इन्द्राय अर्कवत इत्यर्कवते भूतिकाम इति भूतिकामः यत् इन्द्राय घर्मवत इति घर्मवते निर्वपतीति निवपति
शिरः एव अस्यातेन करोति यत् इन्द्राय इन्द्रियावत इति इन्द्रियावते आत्मानम् एव अस्यातेन करोति यत् इन्द्राय अर्कवत इत्यर्कवते भूतः एव अन्नाद्य इत्यन्न अद्ये प्रतीति तिष्ठति भवति एव इन्द्राय अगंहो मुच इत्यगंहः मुचे पुरोडाशम् एकादशकपालमित्येकादश कपालं निरिति वपेत् यः पाप्मना गृहीतः स्यात् पाप्मा वै अभिमातिरित्यभि पाप्मा वै अगंहः इन्द्रम् एव अगंहो मुचमित्यगंहः मुचम् स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव एनम् पाप्मनः अगंहसः मुञ्चति इन्द्राय वैमृधाय पुरोडाशम् एकादशकपालमित्येकादश कपालं निरिति वपेत् यम् महायज्ञ इति महायज्ञः न उपनमेदित्युपानमेत् एते इति वै महायज्ञस्येति महायज्ञस्य अन्त्ये इति तनु इति यत् अर्काश्वमेधावित्यर्क अश्वमेधौ इन्द्रम् एव अर्काश्वमेधवन्तमित्यर्काश्वमेधवन्तम् स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मै अन्ततः महायज्ञमिति महायज्ञं च्यावयति उपेति एनम् महायज्ञ इति महायज्ञः नमति इन्द्राय अन्वृजव इत्यनुरुजवे पुरोडाशम् एकादशकपालमित्येकादश कपालं निरिति वपेत् ग्रामकाम इति ग्रामकामः इन्द्रम् एव अन्वृजुमित्यनुरुजुम् स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मै सजातानिति सा जातान् अनुकानित्यनुकान् करोति ग्रामी एव भवति इन्द्राण्यै चरुम् निरिति वपेत् यस्यासेना असगंशितेत्यसंशिता इव स्यात् इन्द्राणी वै सेनायै देवता इन्द्राणीम् एव स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सा एव अस्य सेनां समितिष्यति ఓం నమో భగవత్యై కళ్యాణదివ్యమూర్త్యై నమో నమః. అదిగో చక్కని పాంచరాత్ర ఆగమ విధానంతో తమ యొక్క దివ్య కళ్యాణాన్ని స్వీకరిస్తున్నటువంటి మాతృమూర్తి మంత్రమూర్తి పద్మావతీదేవి అద్భుతమైనటువంటి సాంకేతిక రూపమైన మాంగళ్య రూపంలో సేవా విశేషాలను అందుకుంటూ గజలక్ష్మి స్వరూపంతో తాను వెనకల సగుణ రూపంగా ఒకవైపు ప్రకాశిస్తూ మరోవైపు సాంకేతిక సగుణ రూపంలో మాంగళ్యంగా భాసిస్తూ అందుకుంటూ ఉన్నారు ఆమె చక్కని ఆరాధనా విశేషాన్ని. జగన్మాతః నమస్తుభ్యం నమస్తుభ్యం దయానిధే దయావతి నమస్తుభ్యం విశ్వేశ్వరి నమోస్తుతే. అగస్త్య మహర్షి అమ్మవారిని ప్రార్థిస్తూ అంటారట్లా, అమ్మా దయా అనేదానికి నిధి లాంటి దానివైనటువంటి జగన్మాత మీకు నమస్సుమాంజలు. విశ్వేశ్వరి అద్భుతమైనటువంటి దయనే చాలా గొప్పదైన ఐశ్వర్యంగా కలిగినటువంటి మీకు నమస్సుమాంజలు. పద్మాలయే నమస్తుభ్యం నమస్తుభ్యం చ సర్వదే సర్వభూతహితార్థాయ వసువృష్టిం సదా కురు. అమ్మా సమస్తమైన ప్రాణుల మీద దయగలిగినటువంటి దానివై సమస్త ప్రాణులకు హితాన్ని కలిగిస్తున్నటువంటి దానివై చక్కగా వసువృష్టిని వర్షాది రూపాలతో కూడినటువంటి ఆ ఐశ్వర్యాన్ని వర్షించవమ్మా అని ప్రార్థిస్తారు. పద్మాలయ మీకు నమస్సుమాంజలు అంటూ మహర్షి అగస్త్యుడు ఇలా సర్వదా సమస్తాన్ని కూడా అందించేటువంటి దానివి
సర్వదాయినివి అటువంటి నీవు మా నమస్సుమాంజలు అందుకుంటూ చక్కగా స్వామివారి యొక్క అనుగ్రహాన్ని మాకు అందించమని ప్రార్థిస్తారు. అదిగో సాంబ్రాణి పరిమళాలతో చక్కగా అమ్మవారు స్వీకరించి పూజా విశేషాన్ని ఘృత నీరాజనంతో చక్కగా సేవను అందుకున్నటువంటిదై అమ్మ అనుగ్రహిస్తూ విశ్వాన్ని తాను ఆనంద ఘృత నీరాజనాన్ని స్వీకరించారు. చిరునవ్వులతో స్వామి సాక్షీభూతంగా అన్నిటినీ కూడా దర్శిస్తూ తాను కర్తగా భోక్తగా కూడా ఉన్నటువంటి వాడై అదిగో చక్కగా మాంగళ్య ధారణ చేస్తూ ఉన్నారు. పద్మావతి రమణ గోవింద గోవింద. స్వేన భాగధేయేనేతి భాగధేయేన ఉపేతి ధావతి సహ ఏవ అస్మై ప్రేతి ధాపయతి ఇంద్రాయ సూత్రాంన ఇతి సూత్రాంనే పురోడాశం ఏకాదశ కపాలమిత్యేకాదశ కపాలం నిరతివపేత్ అపరుద్ధ ఇత్యపరుద్ధః వా సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానత్ సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపడ్గస్తపన్నభితపన్ రోచనో రోచమానః శోభన శోభమానః కళ్యాణః.
ॐ अपरुध्यमान इत्यपरुध्यमानः वा इन्द्रम् एव सुत्रामानमिति सूत्रामाणं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं त्रायते अनपरुध्य इत्यनपरुध्यः भवति इन्द्रः वै सदृङ् सदृङ् देवताभिः आसीत् सः न व्यावृतमिति वि आवृतम् अगच्छत् सः प्रजापतिमिति प्रजापतिम् उपेति अधावत् तस्मै एतम् ऐन्द्रम् एकादशकपालमित्येकादशकपालम् निरिति अवपत् तेन एव अस्मिन् इन्द्रियम् अदधात् शक्वरी इति याज्यानुवाक्ये इति याज्या अनुवाक्ये अकरोत् वज्रः वै शक्वरी सः एनं वज्रः भूत्यै ऐन्धा सः अभवत् सः अबिभेत् भूतः प्रेति मा आधक्ष्यति इति सः प्रजापतिमिति प्रजापतिम् उपेति अधावत् सः प्रजापतिमिति प्रजापतिम् पुनः उपेति अधावत् सः प्रजापतिरिति प्रजापतिः शक्वर्याः अधीति रेवतीं निरिति अमिमीता शान्त्यै अप्रदाहायेत्यप्रदाहाय यः अलम् श्रियै सन् सदृङ् सदृङ् समानैः स्यात् तस्मै एतम् ऐन्द्रम् एकादशकपालमित्येकादशकपालम् निरिति वपेत् इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् इन्द्रियम् दधाति रेवती पुरोऽनुवाक्येति पुरः अनुवाक्या भवति शान्त्यै अप्रदाहाय त्यप्रदाहाय शक्वरी याज्या वज्रः वै शक्वरी सः एनं वज्रः भूत्यै इन्धे भवति एव आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालम् निरिति वपेत् अभिचरन्नित्यभिचरन् सरस्वती आज्यभागेत्याज्य भागा स्यात् बार्हस्पत्यः चरुः यत् आज्ञा वैष्णव इत्याज्ञा वैष्णवः एकादशकपाल इत्येकादशकपालः भवति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणादीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा नमो वेङ्कटेशाय
No.